ष्टति ज्वालमालाकुलं भाति विश्वस्यायतनमलेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुर्प्रचोदयात् वीर्याणि प्रवोचं यः पार्थिवानि विमुने दानुं धियो ध्रुवादित्यरघुं सदत्तं विदर्प्रमाणस्त्रेदोर्गायो विष्णोरराटमसि विष्णो दृष्टमसि विष्णो स्नद्रेः स्तो विष्णोस्योरसि विष्णो धूमसि वैष्णवमसि विष्णवे त्वा ॐ शान्ति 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 ఊర్ధ్వంతిపదే ఓం శాంతి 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 మిరోదిత విదు మండల నిర్మల మలయ జతి
Thank you.
Yeah.
ஆதாரியாய் பசுமலை போட்டு வந்து பாருங்க.